शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् हरि ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वतः स्पृष्ट्वा त्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं जगभूतं जचवाभ्यं उतामृतवशेषानो जगन्मेनातिरोहति एतावानस्य महिमातो जायां स पूरुकः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धउदयपुरुकः पादोस्येह भवत्पुनः ततो विश्वं व्यग्रावशासनानसने अभि ततो विराजजायत विराजो अभिपुरुकः स जातो अत्यरिच्य तपस्यात् भूमिमतो पुरः तस्मादन्या सर्वभूतः सम्प्रेतं बृहदाज्यं पशोस्तां चक्रे वायव्यानारण्या ग्राम्या सचि तस्मादन्या सर्वभूतादिशः सामानि जन्मिरे छन्दागुंसि जन्मिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जेमेषो भयादतः गावो अजन्मिरे तस्मादस्माज्जाता अजावयः तं जन्यं वरेके प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारेकयस्य जगत्पुरुषं व्यददुः कटिधाभ्यकल्पयन् मुखं किमस्यासि किं बाहु किमूरो आदाकुचेते ब्राह्मणोऽस्य मुखमासीर्बाहु राजन्यः कृतः ऊरो तदशल्येषः पद्व्यामुक्षोत्रो अजायत चन्द्रमा मनसो जातसख्योः सूर्यो अजायत श्रोत्राद्वायुष प्राणसमुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोर्द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अजयन् चतुर्गेण हविका देवा जन्यवतन्वत वसन्तोऽस्यासीदाजङ्ग्रेष्महिन्मः शरदभिः सप्तास्यासन् परिदयश्रीः सप्तसमिदः कृताः देवा जत्यनन्तन्वान अवर्णन् पुरुषं पशुं जन्येन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नादेहनाकं महिमानः सतन्त जत्रभो